अर्थापत्ति प्रमाणम् अधिकृत्य पश्यामः। अर्थापत्ति प्रमाणं मीमांसकमते विशिष्टं वर्तते। तत्र पक्षद्वयम् अस्ति। प्राभाकरपक्षः एकः, भाट्टपक्षः अपरः। प्राभाकरपक्षे संशयः कारणं भवति अर्थापत्ति प्रमायाः। भाट्टमते प्रमाणयोः विरोधः अर्थापत्ति प्रमायाः कारणं भवति। नैयायिकाः अर्थापत्तेः पृथक् प्रमाणत्वं न स्वीकुर्वन्ति। अर्थापत्तिस्तु नैवेह प्रमाणान्तरमिष्यते अनुमानगतार्थत्वात् इति व्यतिरेक व्याप्ति बुद्ध्या चरितार्था हि सा यतः इति कारिकावल्यां वर्तते। अर्थापत्तिस्तु नैवेह प्रमाणान्तरमिष्यते व्यतिरेक व्याप्ति बुद्ध्या चरितार्था हि सा यतः इति कारिकावल्यां गुणखण्डे वर्तते। इदानीम् अस्मिन् दिने वयं किं पश्यामः? भाट्टमते अर्थापत्तिः कथं, तार्किकमते अर्थापत्तेः खण्डनं कथं, भाट्टमते अर्थापत्तेः समर्थनं कथं, प्राभाकरमते अर्थापत्तिः कीदृशी, कथं सा अर्थापत्तिः नोपपद्यते इति एतान् विषयान् अद्य वयं पश्यामः। अर्थापत्तिः इति शब्दः वर्तते। अर्थस्य आपत्तिः, अर्थापत्तिः इति अर्थापत्ति प्रमितेः स्वरूपं वर्तते। अर्थस्य आपत्तिः यस्याः सा इत्युच्यते चेत् प्रमाणपरतया व्याख्यानं कर्तुं शक्यते। क्रमेण उदाहरणादिकम् उक्त्वा भाट्टमतं प्रथमतः निरूपयामः। अन्यथानुपपत्त्या यत् उपपादककल्पनं तदर्थापत्तिरित्येवं लक्षणं भाष्यभाषितं। भाष्यकारेण एवमुक्तं दृष्टश्रुतो वा अर्थः अन्यथा नोपपद्यते इति अर्थकल्पना इति उक्तमस्ति। अर्थापत्तिरपि दृष्टः श्रुतो वा अर्थः अन्यथा नोपपद्यते इति अर्थकल्पना। अयम् आशयः दृष्टः इत्यनेन प्रत्यक्षादि प्रमाणेन अवगतः इति उच्यते। श्रुतः इत्यनेन शब्द प्रमाणेन अवगतः इत्युच्यते। दृष्टः इत्यस्य प्रत्यक्षः इत्येव अर्थः नास्ति, प्रत्यक्षादि प्रमाणेन अवगतः अथवा शब्द प्रमाणेन अवगतो वा यः अर्थः अन्यथा अनुपपन्नः भवतीति कृत्वा कश्चन अर्थः कल्प्यते इति। तत्र विषयद्वयं वर्तते। एकः अर्थः अन्यथा अनुपपन्नः अर्थः, अनुपपद्यमानार्थः इति भवति। अन्यः अर्थः उपपादकः इति उच्यते। तत्र प्रसिद्धम् उदाहरणं वर्तते देवदत्तः नीरोगः। सः पीनः भवति, दिवा न भुङ्क्ते, तर्हि रात्रौ सः भुङ्क्ते इति कल्पना क्रियते। देवदत्तः
देवदत्तः अरोगः पीनः दिवा न भुङ्क्ते इति अर्थः अनुपपद्यमानः भवति। किं विना? रात्रिभोजनं विना। रात्रिभोजनम् उपपादकं भवति। अनुपपद्यमानः अर्थः पीनत्वे सति दिवा अभोजनम् इति। इदं प्रसिद्धम्। अत्र किं वदति इति पश्यामः। तत्र च प्रमाणद्वय विरोधः अनुपपत्तिः इति उच्यते। अनुपपत्त्या उपपादकः कल्प्यते। उपपादकः इत्यनेन यः अर्थः कल्पनीयः सः उपपादकः इति उच्यते। पारिभाषिक शब्दः। प्रकृते पश्यतु, प्रमाणद्वय विरोधः भवति। प्रमाणद्वय विरोधः भवति चेत् कश्चन अर्थः कल्प्यते। तेन एवं लक्षणं शिक्षणीयम्। साधारण प्रमाणानाम् असाधारणमानतः विरोधात् अविरुद्धांशे धीरर्थापत्तिरिष्यते। कश्चन प्रमाण विशेषः वर्तते साधारण प्रमाणम्, किंचित् भवति असाधारण प्रमाणम्। तयोः विरोधः भवति। अयं विरोधः अविरुद्धांशे ज्ञानं संपादयति। अविरुद्ध विषयक ज्ञानं भवति चेत् विरोधस्य शमनं भवति। अर्थापत्तेः फलं प्रमाणयोः विरोध शमनं। कथं प्रमाणयोर्विरोधः? साधारण प्रमाणं नाम किम्, असाधारण प्रमाणं नाम किम् इति चेत् तत्र उच्यते यथा जीवनमानस्य गृहाभाव प्रमाणतः विरोधात् कारणीभूतात् बहिर्भावस्य कल्पनम्। तत्र साधारण प्रमाणं देवदत्तः जीवति इति प्रमाणं। बृहस्पतिः उच्चैः वर्तते, उच्चस्थः भवति चेत् तस्य आयुः दीर्घम् इति उच्यते। बृहस्पतिः उच्चस्थः इति ज्योतिषशास्त्रात् अवगम्यते। इदं जीवनमानं। जीवनमानं नाम साधारणस्य मानवस्य सत्वं नाम साधारण्येन अवगम्यते। सः जीवति इति अवगम्यते, विशेष रूपेण नावगम्यते। अत्र जीवति तत्र जीवति इति नावगतम्, जीवति इति अवगतम्। अयं गृहे आगच्छति, पश्यति, गृहे नास्ति इति ज्ञातम्। गृहे नास्ति इति अनुपलब्ध्या ज्ञातम्। ज्योतिषशास्त्रात् सः अस्ति इति ज्ञातम्। विशेष प्रमाणं भवति गृहे नास्ति, गृहे असत्वम् इति विशेषः केनचित् प्रमाणेन अवगतः। सः क्वचित् अस्ति इति ज्योतिषशास्त्रेण अवगतम्। तर्हि अनेन विरोधेन बहिर्भावः कल्प्यते। कुत्रचित् अस्ति इति साधारण्येन अवगतम्, गृहे नास्ति इति प्रत्यक्ष अनुपलब्ध्या अवगतम्। तयोर्विरोधः। अयं विरोधः कथं तत्र शान्तो भवति? बहिरस्ति इति कल्पनया अयं विरोधः शान्तो भवति। कथं विरोधः इत्यादिकम् अग्रे वक्ष्यति। भवता प्रष्टुं शक्यते, क्वचित् जीवति इत्युक्तं, गृहे नास्ति इति अवगतं, तयोः कः विरोधः इति प्रश्नः भवति किल। तस्य प्रश्नसमाधानं स्वयमेव वदति। गणित आगम मूलेन अनुमानेन देवदत्तः गृहे बहिर्वा क्वचित् जीवति इति साधारण्येन अवगम्यते। गणित आगम मूलेन
तत्र गणितागमः दृष्टः गणितागममूलकम् अनुमानं भवति कथम् अनुमानं नाम तत्र उच्चस्थः बृहस्पतिः भवति चेत् अयं शतम् आयुः जीवति इत्येतावदेव अवगतम् परन्तु सः गृहे वा बहिर्वा अस्ति इति अनुमानेनैव अवगम्यते अयं शतवर्षजीवी पुरुषः गृहे वा बहिर्वा भवति गृह बहिः अन्यतर सप्तवान् शतवर्षजीवित्वात् इति अवगच्छति अनन्तरं गृहे नास्ति इति अवगतम् अनुपलब्ध्या अवगतम् तर्हि विरोधः भवति अनुपलब्धि प्रमाणस्य ज्योतिषशास्त्र प्रमाणस्य च विरोधः भवति अविरोधः कथं प्राप्यते बहिरस्ति इति कल्प्य अविरोधार्थं बहिरस्ति इति कल्प्यते इति तदिदं प्रमाणद्वय विरोधकरणकम् अर्थापत्ति ज्ञानम् प्रमाणद्वय विरोधे सति अर्थापत्तिः भवति तत्र न्यायकुसुमाञ्जलिकारः वदति अनियम्यस्य न युक्तिः नानियन्तोपपादकः न मानयोर्विरोधोऽस्ति प्रसिद्धे वाप्यसौ समः इति तत्र द्वितीयार्धम् अनूद्य खण्डयति ग्रन्थकारः तस्य श्लोकस्य अर्थं संग्रहेण वदामि अनियम्यस्य न युक्तिः नानियन्तोपपादकः उपपादकः इति यः उच्यते अन्यथा अनुपन्नः इति यः उच्यते अनयोः व्याप्तिरस्ति नियम्यः नाम व्याप्यः नियन्ता नाम व्यापकः व्याप्य व्यापक भावः अस्ति एवञ्च अनुमानमेव इदम् इति उक्तवान् द्वितीयार्धे किम् उक्तवान् न मानयोर्विरोधोऽस्ति प्रमाणयोर्विरोधः कथं भवति भवता किम् उच्यते जीवनग्राहक शास्त्रं प्रमाणम् इत्युच्यते गृहाभावग्राहकम् अपि प्रमाणम् इत्युच्यते उभयोः प्रमाणमस्ति चेत् विरोधः न भवति पश्यतु लोके इदं रजतम् इति ज्ञानमस्ति नेदं रजतम् इति ज्ञानमस्ति उभयोः प्रमाणत्वम् अस्ति वा उभयोः प्रमात्वं नास्ति एकः भ्रमः तत्र भ्रमस्य प्रमायाश्च विरोधः भवति प्रमाद्वयस्य विरोधः न भवति अमुष्यास्तु अनुमानत्वम् इच्छन्तस्तार्किकाः जगु इच्छन्तः तार्किकाः एवं वदन्ति स्म जगुः इति तत्र न मानयोर्विरोधोऽस्ति प्रमाणयोर्विरोधः भवति वा कुत्रापि यदि तथा उच्यते चेत् प्रसिद्धेवाप्यसौ समः प्रसिद्धस्थलेपि अयं दोषः भवति अनुमानं सर्वमपि गतं स्यात् पर्वतो वन्यमान् धूमादित्यत्रापि अर्थापत्तिः वक्तुं शक्यते इति तत्रत्य पंक्तीनाम् अर्थग्रहणं बहु कठिनं न्यायकुसुमाञ्जलौ अयं ग्रन्थकारः सारं गृहीत्वा अनुद्य खण्डयति प्रमाणयोस्तावद्विरोधः न संभवति प्रमाणयोर्विरोधः न संभवति इदं रजतं नेदं रजतम् इति वत् एकस्य अप्रमाणत्व प्रसंगात् अत्र प्रमाण शब्दः प्रमापरः स्वीक्रियते प्रमयोः परस्परं विरोधः नास्ति प्रमाकरणयोरपि परस्परं विरोधः नास्ति ननु तथापि उक्त प्रमाणयोर्विरोधो दृश्यते इति चेत् प्रमाणयोर्विरोधः दृश्यते किल जीवन प्रमाणस्य गृहाभाव प्रमाणस्य च विरोधः अस्ति किल इति चेत् तदपि आशा मात्रम् इयं केवलम् आशा वस्तुतः विरोधः नास्ति अत्र हि गृहे बहिर्वेति सन्देहास्पदस्यैव देशविशेषस्य गृहाभाव प्रमाणेन बाधो जातः सम्यक् वदति गृहे वा अस्ति बहिर्वा अस्ति इति सन्देहः सन्देह विषयकः देशः
देशः अस्य तु सन्देहः वर्तते। कः सन्देहः? गृहं वा बहिर्वा अस्य पुरुषस्य देशः इति सन्देहः। गृहाभाव प्रमाणेन बाधो जातः। संदेहास्पदं देशविशेषः गृहे नास्ति इति प्रमाणेन बाधितः भवति देशविशेषः। कोऽर्थः देशविशेषः बाधितः इत्यस्य कोऽर्थः इति चेत् जीवनप्रमाणं हि जीवनमात्रं वदति, जीवनमात्रं प्रतिपादयति, अथवा देशसामान्यसम्बन्धं प्रतिपादयति। एतदुभयं गृहाभावप्रमाणेन न स्पृष्टम् आघ्रातं वा, अवगतं वा? जीवनप्रमाणं जीवनमात्रं प्रतिपादयति, अथवा देशसामान्यसम्बन्धं देवदत्ते प्रतिपादयति। न तु तदुभयं देशसामान्यसम्बन्धं वा जीवनप्रमाणं वा गृहाभावप्रमाणं न स्पृशति। एवञ्च प्रमाणयोर्विरोधः एव नास्ति, कथं प्रमाणविरोधेन अर्थापत्तिर्भवति इत्युच्यते इति प्रश्नः। अत्र अयम् आशयः इतोपि स्पष्टतया वदामि। यत्र प्रमाणद्वयस्य विरोधः भवतीति भवता उच्यते, तत्र संशयः भवति। गृहे बहिर्वा इति सन्देहः भवति। सन्देहविषयीभूतः देशविशेषः। अयं देशविशेषः गृहं वा बहिर्वा इति सन्देहास्पदं भवति। अयं देशविशेषः गृहाभावप्रमाणेन बाधितः। कथं? गृहे नास्ति इति ज्ञायते चेत् सन्देहास्पदं न भवति। गृहे नास्ति इति अनुपलब्ध्य ज्ञातं चेत् तत्र किं भवति? सन्देहास्पदं देशविशेषः भवति किल, गृहमिति देशविशेषः, सः बाध्यते। सन्देहास्पदं गृहमिति देशविशेषः बाध्यते। नैयायिकः वदति गृहमिति देशविशेषः बाध्यते, परिशेषात् बहिः इति देशविशेषः अस्ति। अवगतं वा? जीवन अयम् एकः विषयः। तत्र गृहे वा बहिर्वा अस्ति इति ज्ञातम्। अस्य सन्देहो जातः, गृहं वा अस्य आधारदेशः, बहिर्वा इति। गृहे नास्ति इति ज्ञातं चेत् तत्र एकः अंशः डिलीट् भवति। तर्हि अवशिष्टः देशः कः? बहिर्देशः इति नैयायिकरीतिः। तदुपरि वदति जीवनप्रमाणं गृहाभावप्रमाणञ्च परस्परविरुद्धमिति नास्ति। जीवनप्रमाणं जीवनमात्रं विषयीकरोति, देशसामान्यसम्बन्धं विषयीकरोति। गृहाभावप्रमाणं गृहे नास्ति इति बोधयति। कः विरोधः? देशसामान्यसम्बन्धस्य जीवनमात्रस्य गृहाभावेन को विरोधः? देशसामान्यसम्बन्धोऽपि स्यात्, गृहे न स्यादपि। एकम् उदाहरणं वदामि वा?
तत्र पर्वते वह्निः भवति। पर्वते वह्निः वन्यभावस्य च परस्परं वह्निः वन्यभावश्च परस्परं विरुद्धौ। वह्निः महानसीय वन्यभावश्च न विरुद्धौ। वह्निः अपि भवितुमर्हति, महानसीय वह्निरपि न स्यात्। तद्वत् इति चेत् तत्र वदति ईदृशस्य विरोधस्य प्रसिद्धानुमितिष्वपि संभवात् अनुमाजालम् अर्थापत्तिर्ग्रसिष्यते। अपि च प्रसिद्धेवाप्यसौ समः इत्यस्य विवरणं करोति नैयायिकः। एवं विरोधः प्रसिद्ध अनुमितिष्वपि भवति। अनुमाजालम् अनुमिति सामान्यम् अर्थापत्तिः ग्रसिष्यति। कापि अनुमितिः न सिद्ध्यति। व्याख्यानं करोति यत्र धूमः तत्र अग्निः इति व्याप्तिः। व्याप्तिग्राहकं प्रमाणं पर्वतेऽपि अग्निं प्रापयति। यत्र यत्र धूमः तत्र वह्निः। पर्वतेऽपि धूमः अस्ति, पर्वतेऽपि वह्निर्ज्ञातः। तर्हि व्याप्तिग्राहक प्रमाणेन धूमदर्शनेन वा व्याप्तिग्राहक प्रमाणेन सर्वत्र धूमाधिकरणे वह्निर्ज्ञातः, पर्वतेऽपि वह्निर्ज्ञातः। अथवा पर्वते धूमदर्शनेन वह्निः ज्ञातः, पर्वते क्वचित् वह्निः अस्ति इति ज्ञातम्। अनन्तरं किं प्रमाणम्? अनन्तरं पर्वते ऊर्ध्वदेशे वह्निः नोपलब्धः। अनुपलब्धि प्रमाणेन पर्वते ऊर्ध्वदेशे वन्यभावः अवगतः। विरोधः अस्ति। पर्वते क्वचित् वह्निः अस्ति इति ज्ञातं, पर्वते ऊर्ध्वदेशे वह्निर्नास्ति इति ज्ञातं। तर्हि परिशेषात् अधोदेशे वह्निः कल्प्यते। तत्रापि अर्थापत्तिरेव भवति इति प्रश्नः। तस्मात् तत्र अर्थापत्तिः अनुमाने स्थापनीया, अनुमानपक्षे प्रक्षेप्तव्या। देवदत्तः बहिः अस्ति, जीवित्वे सति गृहे असत्वात् इदम् अनुमानम्। यः जीवन् यत्र नास्ति सः ततः अन्यत्र अस्ति। यथा अहं जीवामि, अत्र अस्मि, अहं जीवामि, अन्यत्र नास्मि चेत् अत्र अस्मि इत्यर्थः। अतः पुनः अनुमानं स्पष्टीकरोमि वा? देवदत्तः पक्षः बहिरस्ति, बहिरस्तित्वं साध्यं, जीवित्वे सति गृहे असत्वं हेतुः। यः जीवित्वे सति यत्र नास्ति सः ततोऽन्यत्र वर्तते इति सामान्यमुखी व्याप्तिः। यथा अहम् इति अत्र खण्डनं करोति। तदिदं शिक्ष्यते अस्माभिः विरोधोस्त्येव मानयोः न प्रसिद्धानुमा भंग बहिर्भावे च नानुमा। अस्माभिः शिक्ष्यते तार्किकमतं। प्रमाणयोर्विरोधः अस्त्येव, प्रमाणयोः विरोधः अस्त्येव इति अस्माभिः शिक्ष्यते। प्रसिद्धस्य अनुमानस्य भंगः नास्ति। बहिर्भावः अनुमानेन न सिद्ध्यति, बहिर्भावे च न अनुमान। तत्र प्रमाणयोर्विरोधः नास्ति इति भवता उक्तम्। यदि विरोधः भवति एकम् अप्रमाणं भवति इति भवता उक्तम्। इदं रजतं नेदं रजतम् इत्यत्र तथैव अस्ति किल इति भवता उक्तम्। तत्र वदति सत्यं साधारण असाधारण प्रमा विषये एवं भवति। इदं रजतम् इति असाधारण प्रमा, असाधारण ज्ञान। नेदं रजतम् इति असाधारण ज्ञान। तत्र एकं तु अप्रमा भवति। विशेष रूपेण रजतं गृह्यते,
रजतम इति विशिष्य गृह्यते न रजतम इति रजत भेदः विशिष्य गृह्यते अतः तत्र एकम् अप्रमाणं भवति अत्र तु तथा नास्ति जीवन ग्राहक प्रमाणं यत्र कुत्रचित् सः वर्तते इति साधारण्येन विद्यमानत्वं विषयीकरोति गृहे नास्ति इति बुद्धिः विशेषरूपेण गृहे अभावं विषयीकरोति साधारण प्रमाणस्य त्वसाधारणमानता बाधेऽपि सावकाशत्वात् अप्रामाण्यं न जायते तस्मात् प्रमाणद्वय विरोधः संभवत्येव प्रमाणद्वय विरोधः संभवति इत्येव उच्यते साधारण प्रमाणस्य त्वसाधारण मानतः साधारणं यत् प्रमाणम् अस्ति तस्य असाधारण प्रमाणेन विरोधः यदि भवति सावकाशत्वात् अप्रामाण्यं न जायते बाधेऽपि सावकाशत्वात् अप्रामाण्यं न जायते पश्यन्तु साधारण प्रमाणम् असाधारण प्रमाणम् अनयोर् विरोधः अस्ति चेदपि अप्रामाण्यं न प्रसज्यते अत्र भवन्तः जानन्त्येव सप्तमे पदे जुहोति इति वाक्यमस्ति आहवनीये जुहोति इति वाक्यमस्ति आहवनीये जुहोति इति सामान्यवाक्यं सप्तमे पदे जुहोति इति विशेषवाक्यं तयोः विरोधः अस्ति बाधोऽप्यस्ति सप्तमे पदे गोः सप्तमे पदे होमः कर्तव्यः तदानीम् आहवनीये होमः नास्ति बाधा भवति परन्तु तावता यदाहवनीये जुहोति इति वाक्यम् अप्रमाणं न भवति अन्यत्र चरितार्थम् अन्यत्र तावत् इदं चरितार्थं भवति इति वदति तद्वत् अत्रापि जीवन प्रमाणं गृहाभाव प्रमाणं तत्र तयोर्विरोधः अस्ति चेदपि जीवन प्रमाणं तु बाधितं चेदपि अप्रमाणं न भवति किं गृहे नास्ति इति अवगतं बहिरस्ति किल यत्र कुत्रचित् अस्ति इति यत्र कुत्रचित् अस्ति इति तेन प्रमाणेन अवगतं तत् तस्य का विरोधः यत् पुनरुक्तम् इह अपि संदिग्धं देशविशेषस्य संदिग्धस्य देशविशेषस्य बाधा न जीवन प्रमाणस्य इति तत्र उक्तं संदिग्धः देशविशेषः अत्र वा अस्ति तत्र वा अस्ति इति देशविशेषः संदिग्धः देशविशेषः संदिग्धः गृहे वा अस्ति बहिर्वा अस्ति इति आधारस्य देशविशेषस्य संदेहो जातः सः संदेहः गृहाभाव प्रमाणेन गच्छति गृहाभाव प्रमाणेन गृहे नास्ति इति ज्ञातम् इतः परं संदेहः न भवति किल गृहे वा अस्ति बहिर्वा अस्ति संदेहः गृहे नास्ति इति ज्ञातं चेत् गच्छति इति तार्किकेण उक्तम् अत्र ब्रूमः न्यायमानेनुमानेन देवदत्तस्य जीवने ज्ञातव्यो देशसम्बन्धोऽपि अस्यावस्थिति हेतवे पश्यतु अनुमानेन देवदत्तस्य जीवनं ज्ञातम् पश्यतु देवदत्तः शतवर्षजीवी इति विशिष्य ज्योतिषशास्त्रेण न ज्ञातं ज्योतिषशास्त्रम् एवम् अस्ति चेत् कश्चन एवम् अस्ति चेत् सः 100 वर्षं जीवति इत्येव वदति ततः परं न्यायमाने अनुमानेन अयं देवदत्तः 100 वर्षजीवी अत्र वा तत्र वा अस्ति इति यत्र क्वचित् अस्ति इति अनुमानेन ज्ञातम् देवदत्तस्य जीवने अनुमानेन ज्ञायमाने सरी देवदत्तः जीवति इति ज्ञातम् अनुमानेन यत्र क्वचित् अस्ति इति न देवदत्तः जीवति इति ज्ञातम् मया यत्र क्वचित् इत्युक्तं मास्तु देवदत्तः जीवति इति ज्ञातम्
अस्तु जीवति चेत् कुत्रापि भवेत् किल देशसम्बन्धापि अस्य अवस्थिति हेतवे अवस्थित्यर्थं ज्ञातव्यः सः जीवति चेत् कुत्र अस्ति इति तु प्रश्नः भवति तत् स्थलम् अस्माभिः ज्ञातव्यं तत्र देशत्वसामान्यमात्रं सम्बध्यते यदि तत्र प्रश्नः भवति तत्र देशसामान्यसम्बन्धः ज्ञायते अनुमानेन देशसामान्यसम्बन्धः ज्ञायते इत्युक्तौ प्रश्नः क्रियते देशसामान्यं नाम किं देशत्वम् इति चेत् तर्हि देशत्वसामान्य मात्रं सम्बध्यते यदि देशसामान्यसम्बन्धः लभ्यते चेत् देशसामान्यशब्दस्य देशत्वम् इति यदि अर्थः तर्हि देशत्वसम्बन्धः पुरुषे भविष्यति पुरुषे देशसामान्यसम्बन्धः देशसामान्यं नाम देशत्वं देशत्वसम्बन्धः पुरुषे ज्ञायते चेत् देशत्ववान् पुरुषः देशो भविष्यति तर्हि देशत्वसम्बन्धात् देशस्यात् पुरुषोऽप्यसौ अयम् असौ पुरुषः देशस्यात् ततश्च नियतव्यक्ति देशसामान्यसंश्रितं ज्ञायते जीवनं तस्य क्वचित् जीवति असाविति अतः एवं वक्तव्यम् अनियतव्यक्ति देशसामान्यसंश्रितम् अनियतव्यक्ति नाम असौ क्वचित् जीवति तत्र अनियतव्यक्तिदेश अनियतः कश्चन देशः अनियतव्यक्तिदेशः नाम व्यक्तेः देशः अनियतः अनियतदेशः अनियतदेशसामान्यसंश्रितं जीवनं ज्ञायते अयं जीवति यत्र क्वचित् वा यत्र क्वचित् जीवति वा इति मास्तु यत्र क्वचित् इति वक्तव्यम् तस्मात् गृहे बहिर्वेति संदिग्धमपि कंचन विशेषम् अवलम्ब्यैव प्रमितं खलु जीवनम् तत्र वदति तस्मात् गृहे वा बहिर्वा अयम् अस्ति इति संदेहः भवतु भवति चेदपि कश्चन विशेषः ज्ञातः एव क्वचित् जीवति इति तु ज्ञातं गृहे वा बहिर्वा इति संशयः यदा भवति तदानीं क्वचित् जीवति इति तु ज्ञातमेव वर्तते क्वचित् जीवति इति ज्ञातमेव किल तदेव वदति तस्मात् गृहे बहिर्वेति संदिग्धम् अपि कंचन विशेषम् अवलम्ब्यैव प्रमितं खलु जीवनम् जीवनं कंचन विशेषम् तत्र देवदत्तः गृहे वा बहिर्वा जीवति इति यदा ज्ञायते तदानीं कश्चन देशसम्बन्धः कश्चन विशेषः तेन प्रमितः एव वर्तते तत्र एकस्य विशेषस्य बाधे अन्यग्रहणात् पुरा गृहे वा बहिर्वा इत्यस्ति एकस्य विशेषस्य बाधे गृहसत्त्वम् इति कश्चन विशेषः गृहसत्त्वम् इति कश्चन विशेषः तस्य बाधः भवति गृहे नास्ति अन्यस्य ग्रहणात् पूर्वं बाध्येतैव निरालम्ब जीवन प्रमितिः पुरा इदं पद्यमेव सारमस्ति अत्र समस्त विषये किं वदति पश्यतु क्वचित् अयं जीवति इति ज्ञायते क्वचित् अयं जीवति इति ज्ञातं वर्तते तत्र किं भवति क्वचित् जीवति इत्यनेन देशोऽपि ज्ञातः क्षन्तव्यं क्वचित् जीवति इत्यनेन
गृहदेशोऽपि ज्ञातः बहिर्देशोऽपि ज्ञातः कथं क्वचित् इत्यनेन गृहं बहिः इत्युभयमपि ज्ञातं न हि गृहं बहिः इति विषयस्थानद्वयं विहाय क्वचिदिति किञ्चिदस्ति गृहं बहिः इति स्थानद्वयं विहाय क्वचिदिति किञ्चित् नास्त्येव तर्हि क्वचित् जीवति इति अयं यदा जानाति विशेषं जानात्येव परन्तु झटित्येव गृहे नास्ति इति गृहदेशस्य बाधा ज्ञायते बाधा अनन्तरं बहिस्सत्त्वं ज्ञायते इति वक्तव्यं ततः पूर्वं जीवनप्रमितिः बाध्यते क्वचित् जीवति इत्युक्तं गृहे नास्ति इत्युक्तं तदानीं सा किं चिन्तयति जीवति इति मया गृहीतं गृहे नास्ति इति कश्चन बाधा विरोधानेन गृहीता बाध्येतैव निरालम्ब जीवनप्रमितिः पुरा बहिस्सत्त्वज्ञानात् पूर्वं बहिस्सत्त्व कल्पनात् पूर्वं किम् अस्ति गृहे नास्ति इति ज्ञातं जीवति इति ज्ञातं जीवति इत्युक्तं गृहे नास्ति एवं बहिष्त्वसिद्धेः प्राक् गृहाभावग्रह आगतां प्रतिरोधदशां बहिष्त्वसिद्धेः प्राक् गृहाभावग्रहेण काचन प्रतिरोधदशा वर्तते विरोधदशा वर्तते इमां दशां सूक्ष्माम् अजानन्तः ते तार्किकाः वदन्ति तर्हि सूक्ष्मदशा नाम का इति चेत् गृहे नास्ति इति ज्ञातं ततः पूर्वं जीवति इति ज्ञातं तत्र देवदत्तः गृहे वा बहिर्वा जीवति इति संदेहः अस्ति इति मन्यता अनयोः देशयोर्मध्ये एकस्मिन् देशे देवदत्तः अवश्यं भविष्यति यदा गृहे सः नास्ति इति ज्ञातं तदानीं तत्र बहिः अस्ति इति ज्ञानात् पूर्वम् अयं देवदत्तः कुत्र भवेत् गृहे तु नास्ति कुत्र भवितुम् अर्हति सः जीवनस्य गृहाभावज्ञानस्य च विरोधः भवति विरोधः तत्र ज्ञायते झटिति तद् विरोधस्य शमनं क्रियते बहिरस्ति इति कल्पनया इति तेषाम् अभिप्रायः यदप्युक्तं अनुमानानामपि अर्थापत्तित्वं स्यात् तत्र प्रसिद्धानुमानानामपि अर्थापत्तौ अंतर्भावः भविष्यति इत्युक्तं किल चेत् तत्र वदति पर्वतः अग्निमान् इति कथं भवति किल किं तत् साधारणप्रमाणम् इति चेत् व्याप्तिग्राहकं प्रमाणम् इति वक्तुं न शक्यते प्राभाकराः ये वदन्ति व्याप्तिग्रहणकाले एव पर्वते वह्निमत्वं ज्ञातम् इति भाट्टाः न वदन्ति अनुमान निरूपण काले अस्माभिः उक्तं प्राभाकरमतम् आश्रित्य भवान् वदति तदेव वदति अदृष्टपर्वतः पूर्वं कथं तस्य अग्निशालिताम् अवगच्छेत् पर्वतमेव न दृष्टवान् पर्वतः वह्निमान् इति व्याप्तिग्राहक प्रमाणेन कथं सः जानीयात् न तथा नास्ति धूमेन वह्निः ज्ञायते पर्वते धूमं पश्यति वह्निः ज्ञायते इदम् एकं प्रमाणम् अनन्तरम् ऊर्ध्वदेशे वह्निर्नास्ति इति अनुपलब्ध्या ज्ञायते इदम् अपरं प्रमाणं विरोधः अस्ति अधो देशे वह्निरस्ति इति ज्ञायते इति चेत् तत्र वदति हन्त धूमः अग्निम् अनुमापयति इति वक्तव्यं
तर्हि तु अनुमानं भवतैव स्वीकृतमस्ति। धूमेन पर्वते वह्निं जानाति इति इदमेकं प्रमाणम् इत्युक्तौ धूमेन वह्निं कथं जानाति, अनुमानेन किल जानाति। अतः अनुमानप्रमाणस्य भङ्गः जातः इति कथं वक्तुं शक्यते। न तथा मया नोच्यते। अनुमानप्रमाणम् अस्तु, तथापि तत्र अनुमानमेव प्रमाणं मास्तु इति मया उच्यते। अनुमानप्रमाणेन पर्वते क्वचित् वह्निरस्ति इति ज्ञायते, ऊर्ध्वदेशे वह्निः नास्ति इति अनुपलब्ध्या ज्ञायते, अधोदेशे वह्निरस्ति इति अर्थापत्त्या ज्ञायते इति चेत् इष्टापत्तिः इत्युच्यते। इष्टापत्तिरेव। अधोदेशे वह्निसत्त्वम् अर्थापत्त्या निरूप्यते चेत् अस्माकम् इष्टमेव इति। अपि च अयमपि मुख्यः विषयः। अनुमानं भवता किञ्चित् प्रयुक्तं। देवदत्तः बहिरस्ति, जीवित्वे सति गृह असत्त्वादि इत्युक्तं। तत्र वदति स्वरूपासिद्धिदोषः भवति, तत् स्वरूपासिद्धम् आयुष्मताम् इति परिहासेन आयुष्मतः आयुष्मताम् इति प्रयोगः क्रियते प्राचीनग्रन्थेषु। स्वरूपासिद्धम् इति। जीवित्वे सति गृहाभावः, जीवित्वे सति गृहाभावः एव असिद्धः। कथं? जीवनं निर्विशेषं निरूपयितुमेव न शक्यते। जीवनमात्रस्य निर्विशेषस्य निरूपयितुम् अशक्यत्वात्। अयम् आशयः गृहे नास्ति इति वदति भवान्। गृहे नास्ति इति ज्ञानकाले, बहिस्सत्त्व ज्ञानाभावकाले, बहिस्सत्त्व ज्ञानात् प्राक्काले जीवनमेव भवता ज्ञातुं न शक्यते। गृहे नास्ति इति ज्ञातं, सः जीवति इति भवता कथं ज्ञातुं शक्यते? यदा भवान् गृहे नास्ति चेदपि बहिरस्ति इति जानाति, तदानीं जीवनं तु भवता ज्ञातुं शक्यते। ततः पूर्वं जीवनं ज्ञातुं न शक्यते। जीवनसमुच्चितः गृहाभावोऽपि ज्ञातुं न शक्यते। इदमेव बृहट्टीकायाम् उक्तम् इति वदति। तस्माद् यो विद्यमानस्य गृहाभावः अवगम्यते, यः विद्यमानस्य जीवतः गृहाभावः अवगम्यते, सः हेतुः सः बहिर्भावं न अगृहीत्वा च गृह्यते। बहिर्भावग्रहणात् पूर्वं जीवन विशिष्ट गृहाभावः ग्रहीतुं न शक्यते। जीवनं गृहाभावश्च परस्परं विरुद्धौ। जीवन विशिष्ट गृहाभावः हेतुः इति ज्ञातुं न शक्यते। बन्ध्या पुत्रः इति शब्दवत्। तार्किक ध्वंसनोपायम् एवं रूपमजानत गुरुणा तु प्रलपिता जीवनस्यात्र संशयः। अस्माभिः तार्किक ध्वंसनार्थम् एवम् उपायः कृतः। इमम् उपायम् अज्ञात्वा तत्र प्राभाकराः किं वदन्ति? संशयः कारणं भवति अर्थापत्तौ। अर्थापत्तिः अनुमानं न भवति। अनुमाने हेतुः निश्चितः गमकः। अत्र तु हेतुः संशयितः गमकः इति तैरुक्तम्। जीवनं किल विज्ञातं वेश्मवर्तितया पुरा। जीवनं तु निश्चितमेव वर्तते वेश्मवर्तितया। वेश्मनि अन्यत्र वा अयम् अस्ति। वेश्मवर्तितया जीवनं तु ज्ञातं। तस्मात् जीवन संदेहः भवेत् वेश्मनि अदर्शनात्। जीवन संदेहः कदा भवति? वेश्मनि गृहे सः न दृष्टश्चेत् जीवन संदेहः भवति। संदिग्धं जीवनं चेतत् बहिर्भावस्य बोधकम्। ई संदिग्धं जीवनं बहिर्भावस्य बोधकम् प्राभाकरमतम् अनुवदति। अर्थापत्तेः प्रभावोऽयम्। अर्थापत्तेः कश्चन प्रभावः वर्तते। संदिग्धोऽपि बोधयेत्।
अनुमाने तावत् निश्चितः एव बोधयति अर्थापत्तेर्महिमा यत् संदिग्धमपि जीवनं बहिर्भावं बोधयति एवं जीवन संदेहे स्यात् संदिग्ध विशेषः एवं जीवनं संदिग्धं भवति इति प्राभाकराः वदन्ति जीवन संदेहः भवति एवञ्च विशेषणं संदिग्धं जीवित्वे सति गृहाभावादित्यत्र जीवित्वं संदिग्धं संदिग्ध विशेषणः हेतु विशेषणं संदिग्धमिति संदिग्ध विशेषणः अयं हेतु इति अनुमानत्व निरासः सुकरः अत्र नः अनुमानत्व निरासः सुकरः अस्माकं मते भवति इति प्राभाकरः वदन्ति तदिदम् उपहसनीयम् इदं सर्वथा अयुक्तम् इति वदति जीवनं यदि संदिग्धं गृहाभाव निरीक्षणात् तत्र गृहाभावः गृहे अभावः अनेन ज्ञातः तेन जीवनं संदिग्धं भवति चेत् तर्हि तन्निर्णयः कार्यः जीवन निश्चय कार्य आप्तवाक्यादिना गृहाभाव निश्चय गृहे नास्ति इति ज्ञातं गृहे नास्ति इति जानाति चेत् बहिर्भावं कल्पयति इति प्राभाकरः आह एते वदन्ति जीवन संदेहः भवति इति प्राभाकरः वदति चेत् संदेहः भवति चेत् निश्चयार्थं प्रवृत्तिः कर्तव्या संदेहः भवति चेत् निश्चयार्थं प्रवृत्तिः कर्तव्या का प्रवृत्तिः कर्तव्या आप्तवाक्यादिना सः जीवति वा न वा इति ज्ञातुं प्रयत्नः कर्तव्यः आप्तस्य सविधे गत्वा पृच्छति सः जीवति वा इति पृच्छति तत्प्रिया कंठसूत्रादि चिह्न संदर्शनेन वा अथवा तस्य देवदत्तस्य प्रिया वर्तते किल तस्याः कंठसूत्रं पश्यति कंठसूत्रं दृष्ट्वा ओ सः जीवति इति तथा वा अवगच्छति तत्प्रिया कंठसूत्रादि चिह्न संदर्शनेन वा एवं करोति सः जीवन संदेहवान् यदि भवति जीवनं निश्चिनोति प्रथमतः बहिर्भावं न कल्पयति न च तत्प्रार्थ्यते किंचित् तस्मान्नास्त्येव संशयः अतः न च कस्यापि जनस्य गृहे नास्ति इति ज्ञानेन जीवन संदेहः न भवति अतः संदेह न च तत्प्रार्थ्यते नाम तन्निर्णयार्थं प्रयत्नः न क्रियते इत्यर्थः किंच नास्ति बहिर्भाव ग्रहः संदिग्ध जीवनात् संदिग्ध जीवनं संदिग्धं चेत् बहिर्भावः कल्पयितुं न शक्यते पश्यतु गृहे नास्ति देवदत्तः इति ज्ञातं भवान् किं वदति जीवनं संदिग्धम् इति वदति जीवनं संदिग्धं चेत् किं कर्तव्यं बहिर्भाव कल्पनीयः इति भवान् वदति कल्पयितुं न शक्यते गृहे नास्ति जीवनं संदिग्धं चेत् कदाचित् सः मृतः अपि स्यात् बहिरस्ति इति कथं अस्माभिः कल्प्यते जीवित्वं निश्चितं चेदेव बहिरस्ति इति कल्पयितुं शक्यते गृहे नास्ति जीवति बहिरस्ति इति कल्पयितुं शक्यते गृहे नास्ति जीवनं संदिग्धं चेत् बहिस्तत्वमेव कल्पयितुं न शक्यते यस्मात् जीवति वा नो वा तस्मात् तिष्ठति असौ बहिः इति कल्पयितुं शक्तः कोपरो गुरुणा विना यतः अयं जीवति वा न वा अतः बहिरस्ति इति कल्पना गुरोरेव भवितुमर्हति अन्यस्य न भवति इयं कल्पना अन्यस्य न भवति अतः अस्माभिः किम् उच्यते जीवित्वं निश्चितं
गृहाभावोऽपि निश्चितः तदानीमेव बहिःसत्त्वं कल्पयितुं शक्यते अर्थापत्ति प्रभावेण सर्वं संभवति इति चेत् ओ अर्थापत्ते अयं प्रभावः अस्ति जीवन संदेहः भवति चेत् बहिर्भावः कल्प्यते इति हन्तैवं सर्वभूवस्तूनाम् अदृष्ट्या नास संशये पश्यतु सर्वाणि वस्तूनि अदृष्टानि सर्वाणि वस्तूनि अदृष्टानि इति मन्यताम् तर्हि सर्वाणि वस्तूनि नष्टानि वा इति संशयः भवति अन्यत्र अस्ति इति निश्चयो भवति वा अन्यत्र अस्ति इति निश्चित्य कृतार्थी क्रियतां मनः बहु परिहसति कश्चन पुरुषः वर्तते सः ग्रामान्तरं गत्वा आगतः तस्य पुरुषे तावत् सर्वाणि वस्तूनि गतानि वस्तूनि सर्वाणि न दृष्टानि तस्य नाश संशयः वर्तते इमा मम गमनात् पूर्वं गृहे बहूनि वस्तूनि आसन् इदानीम् एतानि वस्तूनि न सन्ति नष्टानि वा इति संशये सति भवन्मतरीत्या अन्यत्र अस्ति इति कल्पनीयं स्यात् यथा जीवन संशये सति बहिःसत्त्वं कल्प्यते तद्वत् तत्रापि बहिःसत्त्वं कल्प्यताम् तस्मात् संदिग्धता तावत् नैव अर्थापत्ति कारणम् जीवन संशयः अर्थापत्तेः प्रमायाः कारणम् इति पक्षः त्यक्तव्यः अतः अस्मदुक्त विधैव अर्थापत्तिः अतः अस्मदुक्तरीत्यैव अर्थापत्तिः उपपादनीया इति वदति सा पुनर्द्वयी दृष्टार्थापत्तिः श्रुतार्थापत्तिश्च इति तत्र दृष्टार्थापत्तिः श्रुतार्थापत्तिरिति वर्तते दृष्टार्थापत्तिः नाम यत्र त्वपरिपूर्णस्य वाक्यस्यान्वयसिद्धये शब्दोऽध्याह्रियते तत्र श्रुतार्थापत्तिरिष्यते द्वारं द्वारम् इत्युक्तं पिधेहि इति शब्दस्य अध्याहारः क्रियते श्रुत शब्द तत्र तावत् श्रुतार्थापत्तिः श्रुतस्य तत्र अनुपपन्नत्वात् श्रुतस्य द्वारं द्वारम् इत्यस्य अनुपपन्नत्वात् पिधेहि इति शब्दस्य अध्याहारः क्रियते तत्र गुरुमते श्रुतार्थापत्तिः न स्वीक्रियते गुरुमते श्रुतार्थापत्तिः न स्वीक्रियते तत्र तु तेषां मते शब्दकल्पना नास्ति अर्थाध्याहारः स्वीक्रियते अर्थस्य स्मरणं स्वीक्रियते अर्थस्मरणमेव स्वीक्रियते इति कृत्वा श्रुतार्थापत्तिः तेषां मते नास्ति श्रुतस्य अनुपत्तिर्भवति इति कृत्वा शब्दान्तरस्य कल्पना इति तु नास्ति तेषां मते तत् पूर्वे खण्डितम् अर्थाध्याहारपक्षः न सम्भवति शब्दाध्याहारपक्षः एव स्वीकर्तव्यः इति पूर्वमेव उक्तम् तत्र वाक्यपूर्णार्थम् अर्थ एव कल्प्यते इति वाक्यपूर्णार्थम् अर्थस्यैव कल्पना भवति शब्दस्य कल्पना न इति उच्यते चेत् अग्नये जुष्टं निरूपयामि इति एकः मन्त्रः वर्तते शौर्ययागे सूर्यायुष्टं निरूपयामि इति पठ्यते सूर्यरूपः अर्थः एव ऊहितव्यः भवति सूर्याय इति पदस्य कल्पना न स्यात् इति दोषः उच्यते अस्मिन् विषये बहवः अंशाः अस्माभिः द्रष्टव्याः सन्ति परन्तु अर्थापत्ति प्रमाणस्य विषये मतत्रयमपि अस्माभिः उपपादितं वर्तते अत्र कोऽपि प्रश्नः अस्ति चेत् कर्तुं शक्यते।